नमो नमः। अद्य अहं भवद्भ्यः आत्मपरिचयम् आत्मदिनचर्या च प्रस्तुतं करिष्यामि। अतः अहम् आरम्भणामि। मम नाम व्रजः अस्ति। अहं छात्रः अस्मि। अहं शिक्षणशास्त्रमहाविद्यालये पठामि। मम विद्यालयस्य नाम NS पटेल शिक्षणशास्त्र महाविद्यालय अस्ति। मम पितृनाम श्रीमान् हसमुखभाई अस्ति। मम मातृनाम श्रीमती मीनाबेन अस्ति। मम अग्रजः भ्रातृनाम मितः अस्ति। मम अग्रजा भगिनी नाम हर्षिता अस्ति। अहं भारतीय अस्मि। मम मित्रस्य नाम उत्सवः अस्ति। अहं प्रतिदिनं 7 उत्तिष्ठामि। तदनन्तरं दग्धम् अल्पाहारं करोमि च। तदनन्तरं 10 विद्यालयं गच्छामि। 2 भोजनं करोमि। तदनन्तरं 7 अहं गृहम् आगच्छामि। रात्रेन 8:30 भोजनं करोमि। अहं रात्रेन 10 शयनं करोमि। अतः अहं स्वपरिचय एवं स्वदिनचर्या समाप्त करिष्यामि। आभार।